ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वितीयोऽध्याय। संजय उवाच तन्तता कृपयाविष्टम् अश्रुपूर्णकुलेशनम् विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकस्मलविदं विश्वे समुपस्थितम् अनार्यजुष्टवस्यर्घ्यम् अकीर्तिकरमर्जुनो क्लैब्यमासमर्गाम पार्थ नैतैत्वयुपपद्यते शूद्रं हृदय दुर्लभ्यं दिक्तोदिष्टपरन्तप। अर्जुन उवाच कथं भीष्मकं संख्ये द्रोणे च मधुसूदन ईशुभिः प्रतियोत्स्यामि पूजाहोर्वरिसूदन। गुरुन् हत्वा हि महानुभावान् श्रेयो भोक्तो वैषम्येऽपीह लोके। हत्वार्थकामास्तु गुरुनिहैव भुञ्जीय भोगानुरुतिप्रदिग्धान् न चैतद्विद्वं कतरन्नो गुगर्यो यद्वा जयमे यदि वा नो जयेयुः। यानि हत्वा न जिजीवश्यामस्ते वस्थिता प्रमुखे दद्राष्ट्रा। कार्पण्यदोषोपहत्वस्वभावः पृच्छामि त्वां धर्मसंयुच्यतेऽह। यच्चेयस्रस्यानिर्चिस्तं दूहितं मे शिष्यस्तेऽहं साधिमाद्वां प्रपन्नम्। न हि प्रपश्यामि ममापनुद्यात् यच्चोकमुच्योत्समिन्द्रियाणाम् अवाप्य भूमवसपत्नमृदं राज्यं सुरामापि चातिपद्यम्। संजय उवाच एवमुक्तां ऋषिकेशं गुडाकेशं परन्तपौ न योत्स्येति गोविन्दम् उक्ता दूष्णीं बभूवः। तमुमाव ऋषिकेशः प्रहसन्नित भारत सेनयोर्भयो मध्ये विषीदमितं वचः। श्रीभगवानुवाच असोऽद्याद्यवसश्चव्यं प्रज्ञावादास्भाषसे गतासूर्च नानुशोचन्ति पण्डितः। न द्वेवागं जात्वा नाशं न द्वं नेमे जनाधिपाः। न चैव न भविष्यान् सर्वे व्ययमतः परम्। देहिनोऽस्मिन्नत देहे कौमारं यवनं जरा तथा देहान्तिप्राप्ति दृढाश्चीनममुहिति। मात्रा स्पशिशास्मृतुः कौन्तेय शीतोष्णसुखदुःखतः। आगमापायिनो नित्यास्तसानुस्थितिः भारत। यर्यं हीनौ व्यवन्ति ते पुरुषं पुरुषर्षभा समदुःखसुखं धीरं सोऽमृतद्वय कल्पते।
नासस्त विद्यते भावो नाभावो विद्यते सतः उभयोरुपि दृष्टोऽस्यन्दनयोडस्तद्वदर्शितिभिः अविनाशी तु तद्विद्धि येन सर्वान्विदं ततं विनाशम् अव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्य योक्ता शरीरिणः अनार्षिणो प्रमेयस्य तस्मादुद्यस्व भारत ये एनं वीति हन्तारं यस्वैनं मन्त्यते हतम् उभौ तौ न विजानीतो न हन्ति न हन्त्यते न जायते भीम्ते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्यशश्वतोऽयं पुराणो न हन्त्ये हन्त्यमाने शरीरे वेदाविदासिनं नित्यं येनामव्ययम् कथं स पुरुषं पार्थ कङ्गाद्यति हन्तिकम् वासान्ति जीर्याणि यथा विहाय नवानि गृहाणि नरोस्पराणि तथा शरीराणि विहाय जीर्णान्यानि संयाति नवानि देहि नैनदन्तशस्त्राणि नैनं दहिद्भावकः नैचैन क्लीनद्वयापो नासोऽस्ति मारुतः अच्छेद्योद्ययमाद्योम् अक्ले गोस्योय एव च नित्यसर्वगतस्थाणु अचल्योऽं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽस्य मुच्यते तस्माद् विदिदैनं नानुशोचितुमर्हसि अथ चैन नित्यजातं नित्यं वा मन्यसे मृतम् तथापि त्वं महाभागो नैवं शोच्यमर्हसि जातस्य हि ध्रुवो मृत्यो दुर्वजन्ममृत्युस्य च तस्मामपरिहार्येते नाद्वं शोच्यते महर्षि अव्यक्तादीनि भूतानि व्यक्तां यद्यामि भारत अव्यक्तानि निधनान्येव तत्र का परिवेदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यव्यतिदतत्वेच्छयान्य आश्चर्यवैचिद्रमण्य शृणोति श्रुत्वा देवेदन चैव कश्चित् देहि नित्यमद्योय देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोच्यते मर्हसि स्वधर्मपि चावेश्च नाविकीमतु पितुमर्हसि धर्मादियुद्धाद्योयोत् क्षात्रिय यस्य न विद्यते यद्यस्तयोपन्नग स्वर्गद्वारां पावृतम् सुखिनं क्षत्रियः पार्थ लभन्ते युद्धभीष्टम् अथ चेतमिं दैर्म्य संकरां न करिष्यसि
ततः स्वधर्मकीर्ति च हित्वा पापमवाप्स्यसि अकीर्ति चापि भूतानि कथयस्यन्ति देवस्याम् सम्भावितस्य चाकीर्तिः मरणादिदृच्यते भयाद्दुर्बते मांसद्वमकारतः येषाण च द्वं बहुमतो भूत्वा यास्यशीलावगम् अवाच्यवादारं च भूः वसिष्यन्ति दवाहिताः निन्दन्स्त सामर्थ्यं ततो दुःखदरं नु किम् अहतो वा प्राप्स्यसि स्वर्गै जित्वा वा मोक्ष्यसे महीम् तस्माद्दुष्टिश्च कौन्तेय युद्धाय कृतिनिश्चयः सुखदुःखे समे कृत्वा लाभो जयो ततो युद्धाय युध्यस्य नैव पापमवाप्स्यसि येषा देमम्याहतसाङ्ख्ये बुद्धिर्योगी द्विजयरुशृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धबृहास्यसि नेहाम्बिक्रमाणस्योत्से प्रत्योगी न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसाम्यात्मिका बुद्धि एके गुरुनन्दनः बहुशाखाः हन्दयश्च बुद्धो योज्यम्यसाययाम् यां यामिमा पुष्णिपितां वाचं प्रवद्यन्त्यविपर्स्थितः वेदावादरतः पार्थ नान्यदश्रितिवादिनः कामाद्यान्मन् स्वर्गपरा जन्मकर्मफलाप्रताम् क्रियाविशेषबहुलां भोगैयस्य वर्यति प्रति भोगैश्वर्यप्रसन्तानां तया चेत् सतसाम् विवसायात्मिका बुद्धिः समोदौ न विधीयते त्रैगुण्यविषयाद्वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्यस्थो निर्योगस्म आत्मवान् यायानर्थ उद्दपाणि शर्वतः सम्प्लुतो दोतके तावानि सर्वेषु वेदेषु ब्रह्मणस्य विजानतः कर्मण्येवाधिकार्यस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भव मा ते सङ्गोऽस्तु स्वकर्मणि योगस्य करु कर्माणि सङ्गं द्वन्द्वयग सिद्ध्यसिद्धे शमो भूत्वा समत्वयोगव्युच्यते दूरेण खवरे कर्म बुद्धियोगादञ्जयः बुद्धो शरणं मन्विच्छ कृपणा फलहेतवः बुद्धियुक्तो जायातिह उभे सुकृते दुष्कृते तस्मान्योऽध्याय युज्यस्व योगो कर्मसु कौशलम् कर्मञ्च बुद्धियुक्तो हि फलं त्यक्त्वा मनीषिणः जन्मपन्थविनिमुक्ता
पदं गच्छान्यमान्यायम् यदा ते मोहि कलिलं भक्ति विस्यति तदा गन्तासि निर्वेद श्रोतव्यस्य श्रुतस्य च श्रुति विप्रपन्ना ते यदा शास्त्रस्ति निश्चरला समाधज्वला बुद्धिस्त तदो योगमावाप्यसि। अर्जुन उवाच स्थितप्रज्ञकाभासा समाधिस्य केशव स्थितति किं प्रभातेस्त किमासीत् व्रजते किम्। श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् प्रयमनोगतन् आत्मन्येवात्मना दुष्ट स्थितप्रजस्य द्योत्यते। दुःखेषु दुःखमननां सुखेषु विगतस्पृहः वितराभयक्रोधस्थितधीर्मणिमुच्यते। यः सर्वत्रामिभिस्वस्तत्प्राप्य शुभाशुभम् नाभिनन्दी न दृष्टि तस्य प्रजा प्रतिष्ठिता। यदा संहरत्ये चायं कूर्मोदानि सर्वशः इन्द्रियाणीन्द्रियार्थ्योऽभ्यस्तस्य प्रजा प्रतिष्ठिता। विषयां विनिबद्धन्ते निराहारस्य देहिनः रसवर्जं रसोद्यस्य परं दृष्ट्वा निर्वर्तति। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमादीनि हरन्ति प्रभसं मनः। तानि सर्वाणि संयम्य युक्तो आसीत् तमत्परः वसे हि यसेन्द्रियाणि दस्य प्रजा प्रतिष्ठिता। ध्यायतो विषत्पुषः संकस्ते सपजायते संजायते काम क्रोधस्य बीजायते। क्रोधाद्वान्दी सम्मोहात् स्मृतिविभ्रमः स्मृतिबुद्धिनाशो बुद्धिनाशात् प्रणश्यति। रागद्वेषव्यक्तेस्तु विषयानि निन्द्रियेचरन् आत्मवश्ये विधेयात्मा प्रसादमधिगच्छति। प्रशाते सर्वदुःखानां हानिरस्योपजायते। प्रसन्नचेतस्यो य बुद्धिपर्यवतिष्ठते। नासीत् बुद्धियुक्तस्य न चायुयुक्तस्य भावना न चाभावद्यशान्तिः अशान्त्य कुतु सुखम्। इन्द्रियाणि हि चरतां यन्मनोनुविधीयते तदस्य हर्ते प्रज्ञा वायुर्नामीमिवासि। तस्माद्यस्य महाभागो निर्गृहीतानि सर्वशः। इन्द्रियाणि इन्द्रियार्थस्य प्रजा प्रतिष्ठिता। यानि निशा सर्वभूतानां तस्य जागृति संयमी। यस्यामि जागृति भूतानि सा निशा पश्यतो मुने। आपूर्ण्यमामचलप्रदिष्टं समुद्रां प्रविशन्ति यद्वद्
तद्वकामायं प्रविशन्ति सर्वे सा शान्तिमाप्नोति न कामकामी विहाय कामान्य सर्वान् भूमायश्चरिति निष्प्रगग निर्ममो निरहङ्कार सा शान्तिमधिगच्छते येषा ब्राह्मणी स्थिति पार्थ नैनो प्राप्य विभूयति स्थित्वा सामन्तकालेऽपि ब्राह्मणी निर्वाणमुच्यते। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोग नाम द्वितीयोऽध्यायः। ॐ श्रीकृष्णामस्तु।